कीलकस्तोत्रम् ऋषिरुवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयाल् मन्त्राणामभिकीलकम् सोऽपि क्षेममवाप्नोति सततं जपतल्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि येतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो न औषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारसः समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्रणाम् सोऽपि क्षेममवाप्नोति सर्वमेव न संशय कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहित ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितम् यो निष्कीलां विधायैनां नित्यं जपति संस्फुटम् स सिद्धः स गणः सोऽपि गन्धर्वो जायते वने न चैवाप्यटतस्तस्य भयं क्वापीह जायते नापमृत्युवशयाति मृतो मोक्षमवाप्नुयाल् ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि च यल्किञ्चिद्दृश्यते ललनाजने तत्सर्वं तल्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तल् ऐश्वर्यं यल्प्रसादेन सौभाग्यारोग्यसम्पद शत्रुहानि परो मोक्षस्तूयते सा न किं जनैः इति कीलकस्तोत्रम्।